श्रीहरिः श्रीगणेशाय नमः। रुद्राष्टाध्यायी प्रथमोऽध्यायः। श्रीगणेशाय नमः। हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधं मा गायत्री त्रिष्टुप् जगत्यानुष्टुप् पङ्क्त्या सह बृहद्विष्णीयाककुप्सूचीभिः शम्यन्तु त्वा द्विपदाजाश्च चतुःपदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचीभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदैव्याः पूर्वे कां पन्थामनुदृश्य धीरा अन्वालेभिरे रथयो नरस्मिन्न जज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिकाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो जज्ञे क्रीडवन्ति विदधे उदीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन जज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन्निचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रत्नाभाविवाराः यस्मिंश्चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारतिरस्वानिव जन्मनुज्ञाने नीयते भीषुभिर्वाजिनः रत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। द्वितीयोऽध्यायः। हरिः ॐ मा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्ञायांश पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येह भवत्पुनः ततो विक्वं विक्रामत्सासनानशने अभि ततो विराडजायत विराजो अधिपूरुषः स जातो अत्यर्च्यत पश्चाद्भूमिमथो पुरः तस्माज्ज्ञात् सर्वहुतः संहृतं मृगदाज्यं पशुस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च ये तस्मात् सर्वहुतरिचः सामानि जद्गिरे छन्दागुंसि जद्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त ये के चोभयादतः गावो अजगिरे तस्मात् तस्माज्जाता अजावयः। तं जर्यम्बरैः प्रोक्षन् पुरुखञ्जातमग्रतः तेन देवा अयजन्त साध्यारिकयश्च जे यत्पुरुखं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य निर्वैश्यः पद्भ्यागुं शूद्रो अजायत। चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत। श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौः समवर्तत। पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन्। यत्पुरुषेण हविषा देवार्यमतन्वत। वसन्तोऽस्यासीराज्यं ग्रीष्म इद्मः शरद्धविः। सप्तास्यासन् परिधयश्रीः सप्त समिधः कृताः। देवा यज्ञन्तन्वाना अवदन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न। तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। अद्भ्यः संवृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे। तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे। वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात्। तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय। प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते। तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा। यो देवेभ्य आतपति यो देवानां पुरोहितः। पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मये। रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्। यस्मैवं ब्राह्मणो विद्यातस्य देवा आसन्वसि। श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनौ व्यात्तम्। इष्णन्निखाणामुम्बैखाण सर्वलोकं वैखाण। तृतीयोऽध्यायः। हरिः ॐ मा आशुः शिशानो वृषभो न भीमो गणागणः क्षोभणश्चरकणीनां संक्रन्दनो निमिष एकवीरः शतगुंसेना अजयत्साकमिन्द्रः। संक्रन्दनेना निमिषेण जिष्णुना जुत्कारेण दुष्यवनेन जिष्णुना तदिन्द्रेण जयत तत्सहध्वञ्जुधो नर इकुहस्तेन वृष्णा। स इकुहस्तैः शनिगङ्गिविर्वसि सगुं सृष्टा सयुत इन्द्रो गणेन। सगुं सृष्टायुत्सोमपा बाहुसर्दिग्रधन्वा प्रतिहिता वीरस्ता। बृहस्पते परिधीयारथेन रक्षोहामितना अपबाधमानः। प्रभञ्जन् सेनाः प्रमृणो युधा जयन्नस्माकमेध्यवितारतानां। बलविज्ञायस्तवीरः प्रवीरः सहस्वान् वाजी सहमान उग्रः। अभिवीरो अभिसत्त्वासहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित। गोत्रभिदं गोविदं वज्रबाहुञ्जयन्तमजप्रमृणन्तमोजसा। इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं रवध्वम्। अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः। दुष्यवनः पृतनाखाडयुध्योऽस्माकगुंसेना अवतु प्रयुत्सु। इन्द्र आसान्नेता बृहस्पतिर्दक्षिणाद्यः पुर एतु सोमः। देवसेनानामभिभञ्जतीनां मरुतो जन्त्वब्रह्म। इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्द उग्रह्म। महामनसां भुवनच्यवानां गोपो देवानां जयतामुदस्तात्। उद्धरिखयमघवन्नायुधान्युत्सत्त्वनां मामकानां मनागुंसि। उद्वृत्रहन्वारिणां वारिणान्युद्रधानां जयतां जन्तु गोखाः। अस्माकमिन्द्रः समृते बुध्वजे अस्माकञ्जायिकवस्था जयन्तु। अस्माकं वीरा उत्तरे भवन्तु स्मा उदेवा अवताः वेकु। अमीकाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यपे परेहि। अभिप्रेहि निर्दहर्त्सु शोकैरन्धेनामित्रास्तमसा सचन्ताम्। अवसृष्टा परापदशरव्ये ब्रह्म सगुंसिते। गच्छामित्रान् प्रपद्यस्व मामेकां कञ्चनोच्छिखः। प्रेता जयता नर इन्द्रो वः शर्म गच्छतु। उग्रावः सन्तु बाहवो नादृग्या यथा सत। असौ जासेना मरुतः परे कामव्येति न ओजसा स्पर्धमाना। ताङ्गूहतमसा पव्रतेन जथामि अन्यो अन्यन्न जानन्न। यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव। तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु विश्वाहा शर्म गच्छतु। मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम्। पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। चतुर्थोऽध्यायः। हरिः ॐ मा विभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्दधदिज्यपतावविहृतम्। वातजूतो जो अभिरक्षति तमना प्रजाः उपोकपुरुधा विराजति। उरुत्यञ्जातवेदसन्देवं वहन्ति केतवः। दृशे विश्वाय सूर्यं येना पावकचक्षसा पुरण्यन्तं जना अनु त्वं वरुण पश्यसि। दैव्यावद्वर्जु आगतगुं रतेन सूर्यत्वचा। मध्वाजगुं समञ्जाथे तं प्रत्नतायं वेनश्चित्रं देवानां। तं प्रत्नता पूर्वता विश्वते मथा ज्येष्ठतातिं वरैकदगुं स्वर्विदम्। प्रतीचीनं वृजनन्दोहसे धुनिमाशुञ्जयन्तमनुया सुवर्धसे। अयं मेनश्चोदयत् कृष्णिगर्भा ज्योतिर्जरायुरजसोऽभिमाने। इममपागुं सङ्गमे सूर्यस्य शिशुण्ड विप्रावति वीरिहन्ति। चित्रं देवानामुदगादिनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः। आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तुकश्च। आनङ्गिडाभिर्विदथेषु स्वस्ति विश्वानरः सविता देव एतु। अपि यथा जुवानो मत्सदानो विश्वं जगदभिपित्वे मनीखा। जगद्य गच्छ वृत्रहन्मुदगा अभिसूर्य सर्वं तदिन्द्रते वशे। धरणिर्विश्वदर्शतो ज्योतिकृदसि सूर्य विश्वमाभासि रोचनम्। तत्सूर्यस्य देवत्वं तन्महित्वं मर्या कर्तुर्विततगुं सञ्जभार। जदेदयुक्तहरितः सदसादाद्रात्रिवासस्तनुते सीमस्मै। तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्योरुपस्थे अनन्तमन्यदृशस्य पाजः कृष्णमन्यद्धरितः संभरन्ति ब्रह्मः असि सूर्यबलादित्यमः असि महस्ते सतो महिमा परस्य सिद्धा देवमः असि वत्सूर्यशवसा महा असि तत्रा देवमः असि मन्ना देवानाम सुजः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य वक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरगुंहसः पिपृता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो जाति भुवनानि पश्यन्। पञ्चमोऽध्यायः। ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोत इकवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः जामिकुं गिरिशन्तस्ते बिभर्त्यस्तवे शिवां गिरित्रतां कुरु माहि गुंसीः पुरुषं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहीश सर्वाञ्जं भयं सर्वाश्च जातु धान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैकागुं ईमहे असौ जोपसर्पति नीलग्रीवो विलोहितः उदैनङ्गोपा अदृश्रन्नदृश्रन्नुदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सत्वानो अन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्ज्याम् जाश्च ते हस्तैकवः पराता भगवो भव विद्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जाइकव आहुरस्य निखङ्गधिः जाते हेतिर्निदृष्टमहते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो ज इकुरिस्तवारे अस्मन्निधेहितम् अवतत्यधनुष्वगुं सहस्राक्षसते कुधे निशीर्षशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितं मानोपधीः पितरं मोदमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुषि मानो गोकुमानो अस्वे कुरीरिखः मानो वीरान् रुद्रभामिनो बहिर्हविकमन्तः सदमिर्वाहवामहे। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो। नमः सुपिञ्जराय त्रिकीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्नुषाय व्याधिनेनानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभाय सेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इकुदिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिघांसद्भ्यो मुष्णतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीकिणे गिरिचराय कुरुञ्चानां पतये नमो नम इकुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धामद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उग्रणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रतिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्गृहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः श्वनिभ्यो मृगायुभ्यश्च वो नमो नमः सभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शितिविष्टाय च नमो मे दुष्टमाय चेकुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बर्खीयसे च नमो वृद्धाय च सवृद्धे च नमोऽग्र्याय च प्रथमाय च नम आशवे च जिराय च नमः शीघ्राय च शीभ्याय च नम ऊर्म्याय च वसवन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च। नमो मध्यमाय च पगल्भाय च नमो जघन्याय च पुत्न्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च सेम्याय च नमः श्लोक्याय च वसान्याय च नम उर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नम आशुखीणाय च सुरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृशाय च नमो निखङ्गिणे च कुदिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो विद्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ध्याय च वर्ध्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शक्त्याय च फेन्याय च नमः शिखत्याय च प्रवाहाय च नमः किगुंसिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नम इरिण्याय च प्रपत्याय च नमो व्रजाय च गोष्ठ्याय च नमस्तल्प्याय च गेहजाय च नमो हृदजाय च निवेद्याय च नमः काट्याय च गवरेष्ठाय च नमः सुख्याय च हृदयाय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नम उद्गुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नम इकुकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वः किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानां मेघां पशूनां मा भेर्मारोमोचनः किञ्चना ममत इमा रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतीः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनूः शिवा विश्वाहा भेखजी शिवा रुद्रस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हेतिर्वृणक्तु परित्वे तस्य दुर्मतिरघायोः। अवस्थिरामघवद्भ्यस्तनुक्वमीध्वस्तोकाय तनयाय मृड मीढुष्टमशिवतमशिवो नः सुमना भव। परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभ्रता गहि। विगिरिद्रविलोहित नमस्ते अस्तु भगवः। जास्ते सहस्रगुंहेतयोन्यमस्मन्निव पन्तु ताः। सहस्राणि सहस्रशो बाहोस्तव हेतयः। तासामीशानो भगवः पराचीना मुखाकृति। असङ्ख्याता सहस्राणि ये रुद्रा अधिभूम्याम्। एकागुं सहस्रयोजने वदन्वानि तन्मसि। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि। एकागुं सहस्रयोजने वदन्वानि तन्मसि। नीलग्रीवाः शितिकण्ठादिवगुं रुद्रा उपसृताः। एकागुं सहस्रयोजने वदन्वानि तन्मसि। नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः। एकागुं सहस्रयोजने वदन्वानि तन्मसि। जे वृक्षे कुसपिञ्जरा नीलग्रीवा विलोहिताः। एकागुं सहस्रयोजने वदन्वानि तन्मसि। जे भूतानामधिपतयो विशिखासः कपर्दिनः। एकागुं सहस्रयोजने वदन्वानि तन्मसि। ये पथां पतिरक्षय ऐलवृदा आयुर्युधः। एकागुं सहस्रयोजने वदन्वानि तन्मसि। ये तीर्थानि प्रचरन्ति त्रिकाहस्तानि खङ्गिणः। एकागुं सहस्रयोजने वदन्वानि तन्मसि। जेन्ये कुविविध्यन्ति पात्रे कुपिबतो जनान्न। एकागुं सहस्रयोजने वदन्वानि तन्मसि। ज एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे। एकागुं सहस्रयोजने वदन्वानि तन्मसि। नमोऽस्तु रुद्रेभ्यो जे दिवि जेखाम्बर्कमिकवः। तेभ्यो दशप्राचीर्दश दक्षिणा दश प्रतीचीर्दशोधीचीर्दशोर्ध्वाः। तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मोजश्च नो द्वेषितमेकाञ्जं वेदध्मः। नमोऽस्तु रुद्रेभ्यो जेन्तरिक्षे जेखाम्बात इखवः। तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोधीचीर्दशोर्ध्वाः। तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिग्मोजश्च नो द्वेष्टितमेकाञ्जं वेदध्मः। नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां जेखामन्नमिखवः। तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोधीचीर्दशोर्ध्वाः। तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिग्मोजश्च नो द्वेष्टितमेकाञ्जं वेदध्मः। षष्ठोऽध्यायः। हरिः ॐ मा वयगुं सोमव्रते तव मनस्तनूकुबिभ्रतः प्रजावन्तः सचेमहि। एकतेर्द्रभागः सहस्वस्राम्बिकया तञ्जुकस्वस्वाहैकते रुद्रभाग आखुस्ते पशुः। अवरुद्रमदीमः जवदेवन्त्र्यम्बकम् यथा नो वस्य संस्करद्यथा नः श्रेयसंस्करद्यथा नो व्यवसाय यात। भेखजमसि भेखजङ्गवेश्वाय पुरुषाय भेखजम्म सुखं मेघाय मेख्यै। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम्। उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः। एतत्ते रुद्रावसन्तेन परो मूजवतोतीः अवदत धन्वापि नाकावसः कृतिवासा अहिगुंसन्नः शिवोतीः त्रायुखञ्जमदग्नेः कश्यपस्य त्रायुखम् जद्देवे कुत्रायुखं तन्नो अस्तु त्रायुखम् शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेन्नाध्याय प्रजननाय राय स्वोभाय सुप्रजास्त्वाय सुवीर्याय। सप्तमोऽध्यायः। हरिः ॐ मा उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासहवाश्चाभिरुवाच विक्षिपः स्वाहा। अग्निगुं हृदयेनाशनिगुं हृदयाग्नेण पशुपतिं कृष्णहृदयेन भवञ्जग्ना सर्वं मतस्नाभ्यामीशानं मन्युना महादेवमन्तः परसव्येनो ग्रन्देवं वनिष्ठुना वसिष्ठहनुः सिंहिनिकोश्याभ्यां मा उग्रं लोहितेन मित्रगुं सौभृतेन रुद्रं दौर्भृतेनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यगुं रुद्रस्यान्तः पार्श्व्यं महादेवस्य जगृच्छर्वस्य वनिष्ठुः पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा दियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेकजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यागुं स्वाहा। अष्टमोऽध्यायः। हरिः ॐ मा वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे स्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जुज्ञेन कल्पन्तां मा प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च म आधीतं च मे वाक् मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जुज्ञेन कल्पन्तां मा ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थीनि च मे परुगुंसि च मे शरीराणि च म आयुष मे जरा च मे जज्ञेन कल्पन्तां मा ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे वश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भर्तिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जज्ञेन कल्पन्तां मा सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमाणं च मे सूक्तं च मे सुकृतं च मे जज्ञेन कल्पन्तां मा ऋतं च मे मृतं च मे यक्ष्मं च मे नामय च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जज्ञेन कल्पन्तां मा। जन्ता च मे धर्ता च मे क्षेम च मे धृतिश्च मे विश्वं च मे माश मे संविच मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च मे दशेन कलन्दाम शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जल्गेन कल्पन्ताम् ऊर्ग च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सखिश्च मे सपीतिश्च मे कृतिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिर्यं च मे जज्ञेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे क्षितं च मे नं च मे क्षु च मे जज्ञेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्य च मे सुगं च मे सुपद्यं च मरिधं च मरिधि च मे कृतं च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे जज्ञेन कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माकाश्च मे तिलाश्च मे मृगाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जज्ञेन कल्पन्ताम् अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे प्रभु च मे जज्ञेन कल्पन्ताम् अग्निशम आपश्च मे वीरुदश्च म ओखरयश्च मे कृष्णपच्याश्च मे कृष्णपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जज्ञेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे सतिश्च मे अर्थश्च म एमश्च म इत्या च मे गतिश्च मे जज्ञेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे ऊखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जज्ञेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जज्ञेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जज्ञेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च म उपागुंसुश्च मेऽन्तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च मे जज्ञेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पार्थिवतश्च मे हारियोजनश्च मे जज्ञेन कल्पन्ताम् श्रुतश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिकवणे च मे पूतभृच्च म आधवनीयश्च मे वेदिश्च मे बरहिश्च मे बभृतश्च मे स्वगाकारश्च मे जज्ञेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे रथश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मेऽङ्गुलयः चक्वरयो दिशश्च मे जज्ञेन कल्पन्ताम् व्रतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वशी बृहद्रथन्तरे च मे जज्ञेन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जज्ञेन कल्पन्ताम्। चतस्रश्च मे ष्टौ च मे ष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे द्विगुंसतिश्च मे द्विगुंसतिश्च मे चतुर्विगुंसतिश्च मे चतुर्विगुंसतिश्च मे अष्टाविगुंसतिश्च मे अष्टाविगुंसतिश्च मे द्वात्रिगुंसश्च मे द्वात्रिगुंसश्च मे षट्त्रिगुंसश्च मे षट्त्रिगुंसश्च मे चत्वारिगुंसश्च मे चत्वारिगुंसश्च मे चतुश्चत्वारिगुंसश्च मे चतुश्चत्वारिगुंसश्च मे अष्टाचत्वारिगुंसश्च मे द्वितीयेन कल्पन्ताम् त्र्यविश्च मे त्र्यवी च मे द्वितीयवाट् च मे द्वितीयौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तृजवाट् च मे तृजौही च मे चतुर्येन कल्पन्ताम् पष्टवाट् च मे पष्टौही च म उक्षा च मे पशा च मरिखवश्च मे वेहश्च मे नृमाश्च मे धेनुश्च मे चतुर्येन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा बसवे स्वाहा हर्पतये स्वाहा नेमुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राण्मित्राय जन्तासि यमन ऊर्जे त्वा विश्वे त्वा प्रजानान् त्वाधिपत्याय आयुर्ज्ञेन कल्पतां प्राणो ज्ञेन कल्पतां चक्षुर्ज्ञेन कल्पतां श्रोत्रं ज्ञेन कल्पतां वाग्ज्ञेन कल्पतां मनो ज्ञेन कल्पतामात्मा ज्ञेन कल्पतां ब्रह्मा ज्ञेन कल्पतां ज्योतिर्ज्ञेन कल्पता भुङ्गर्ज्ञेन कल्पतां पृष्ठं ज्ञेन कल्पतां ज्ञो ज्ञेन कल्पतां स्तोमश्च जजुश्च ऋक् च बृहच्च रथन्तरं च स्वर्देवा अघन्मामृता अभूम प्रजापतेः प्रजा अभूम वेश्वाहा। शान्त्याध्यायः। हरिः ॐ मारीचं वाचं प्रपद्ये मनोजयुः प्रपद्ये नाम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वादितृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः कया नश्चित्र आभुवधूति सदा वृधः सखा कया सतिष्ठया कृता कस्मा सत्यो मदानां मग्गुं इष्टो मत्सदन्धसः दृढाचिदारुजेभसु अभिगुणः सखीनामविता चरित्रीणां शतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दसे बृहन्न कया स्तोतृभ्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्ति द्विपदे शञ्चतुष्पदे शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतां शन्नस्तपतु सूर्यः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्षतु अहानि सम्भवन्तु नः शकुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रावूकणा वाजसातौ समिन्द्रा सोमा सुविदाय संयोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः स्योना पृथिविनो भवानुचरा निवेशनी गच्छानः शर्म सप्रथाः आपो इष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनयथा जनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः। शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। धृते दृग्गुंहमामित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मा मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे। धृते त्रिगुंहमाज्योक्ते सन्दृशि दिव्या संज्योक्ते सन्दृशि दिव्या सम्मा। नमस्ते हरसे शोचिके नमस्ते अस्पर्शिके अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव। नमस्ते अस्तु विद्युते नमस्ते स्तनयितवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु। षण्णः कुर्प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियाण आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु ज्योष्मान् वेष्टिजं च वयं विद्मः। तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रक्रमाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात। स्वस्ति प्रार्थनामन्त्राध्यायः। हरिः ॐ मा स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ पयः पृथिव्यां पय ओषधीषु दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मजम्म। ॐ विष्णोरायमेघ्यैत्रे श्रीवर्धनं वैष्णवमसि विष्णवेदमिव बन्धनानिर्देवता सूर्यं वेदनं वसवो देवता देवतेन्द्रो देवता कृत्तिवासाद्यैरानमनपद्यामि सद्यो जातायै नमो नमः। भवस्य भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः। श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः। श्रीकरणाय नमः। कल्याणाय नमः। बलाय नमः। बलप्रवसनाय नमः। सर्वभूतदमनाय मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो उग्रघोरतरेभ्यः धुरेभ्यः सर्वेभ्यो नमस्ते अस्तु शिवरूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो भविष्याना सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शिवो नामाशिवोऽस्याभ्यां नमस्ते देवतायाम्यायुकेन्याय प्रजननाय प्रजाय सुवीर्याय ॐ विश्वानि देवाविदसुरितानि वरेषु जगत्सर्वस्य वासुः पशुपतेः शान्तिरोगतयः शान्तिः लोहितायतयः लोहिताय देवाः शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः शान्तिर्यः स्वाहा। ॐ सर्वेभ्यः वेदाभ्यः स्वरसो यत्साभ्यः वैनमेतद्वेदानामुरसेनाभिकिञ्चति। ॐ शान्तिः शान्तिः। सञ्जासाय यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव सर्वेह परमेश्वरा। अनेन कृतेन श्रीवाभिषेककर्मणा श्रीभवानी शङ्करे महारुद्रप्रियतां नमः। ॐ श्री।